स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः श्रीराम ऋषिकेशाय नमः पद्मनाभं दामोदर संकर्षवास्तं पृथ्वीनारायणं पुरुषोत्तमक्षणार समचिन्नार्थं मित्रहरं श्रीकृष्णाय नमः మూపుడు తగులుతది ప్లేట్ ఇరా तस्यर्थं यजमानस्य नूतन गृहे वास्तु दोष निवारणार्थं वास्तु हवनाख्य कर्म करिष्यमाणः आदित्यादि नवग्रहदेवता पुरुष सूक्त विधानेन हवनं करिष्ये चुट्टू तिप्पि मध्यलो वेसि ओम अग्निं प्रतिष्ठाप्य भूर्भुवस्रवमिति अग्निं प्रतिष्ठाप्य नमस्कारं చేసుకోండి ओम चत्वारि शृंगत्रयोस्य पादाद्वय शीर्षे सप्तहस्तासोस्य त्रिधा बद्ध वृषभरवीति महादेवमध्यागुं आविवेश ओम अये नमः हुतावहाय नमः हुताशने नमः कृष्णवत्मने नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः ओम जातवेदसे नमः ओम आदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुवा ओम एकं द्वि त्रीणि चत्वारि ओम सोमाय स्वाहा చెట్ల మళ్ళీ తీసుకోండి అట్లాగే ఓం సోమాయ దక్షిణార్థ పూర్వార్ధే సోమాయ ఇదన్నమమ మళ్ళీ ఏకం ద్వి త్రీణి చత్వారి सोमाय स्वाहा ओम अग्नये स्वाहा उत्तरार्धे पूर्वार्धे अग्नये नमः सोमाय स्वाहा दक्षिणार्ध पूर्वार्धे सोमाय इदं नमः मध्ये अग्नये स्वाहा अग्नय इदं नमः ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय स्वाहा ओम विष्णवे स्वाहा ओम मधुसूदनाय स्वाहा ओम श्री ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनघु स्वाहा स्वाहा अन्नपुడు నియేయండి ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్ నోతిభిः सीदसादनघु स्वाहा ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్ నోతిభిः सीदसादनघु क्लीं क्लीं ग्लौं गङ्गणपतये वरवरद सरोजनमे विश्वाने स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरद सरोजनमे विश्वाने स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरद सरोजनमे विश्वाने स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये प्रदाय स्वाहा ओम वाणी प्रदाय स्वाहा ओम अव्ययाय स्वाहा ओम सर्वसिद्धिप्रदाय स्वाहा ओम शर्वतनयाय स्वाहा ओम शर्वरी प्रियाय स्वाहा ओम सर्वात्मकाय स्वाहा स्वाहा ओम श्योना प्रतिभवान् अक्षरानिवेशने चारण सर्वदा स्वाहा स्वाहा ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदस्य द्वैष्यः अध्याकुं शूद्रो जायत स्वाहा चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत स्वाहा नाभ्या आसीदन्तरिक्षम् आदित्यवर्णं तमस्तुवारे सर्वाणि रूपाणि विद्यधीरः नामानि कृत्वाभिवदन्निधास्ते स्वाहा धाता नारायणं विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ओम यज्ञेन यज्ञमयं स्थानधर्माणि प्रथमान्यासन् देहनाथं महिमानस्वन्दे यत्र पूर्वे साध्या सन्ति देवाः स्वाहा नारायण विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ओम नारायण विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ओम हिरण्यवर्णां हरिणीं सुवर्णरजतसृजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममाव स्वाहा तां आवह जातवेदो लक्ष्मीं मुनपगामिनीं यस्यां हिरण्यं देयं गामस्वं पुरुषाणहं स्वाहा अश्वपूर्वां रथमज्जां अस्तिनाद प्रबोधिनीं
श्रियं देवीमुपह्वये श्रीर्मा देवी जुषदां स्वाहा कांसोऽस्मिनां हिरण्यप्राकारामारुद्रां ज्वलन्तीं तृप्तां तपयन्तीं पद्मेस्तां पद्मवर्णां त्वामिह बह्वये श्रियं स्वाहा चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवज्येष्ठामुदारां तां पद्मिनीमेघं शरणमहं प्रपद्य लक्ष्मीर्मेण स्थितां त्वां वृणे स्वाहा आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य बलान्तप्रसादन्तमायान्तरायाश्च बाह्या लक्ष्मीः स्वाहा उपैतमां देवसहकीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे स्वाहा शुद्धिवासामनां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिन समृद्धिं च अन्तराधर्षां नित्यपुष्ठां गरीषिणीं ईश्वरीगुं सर्वभूतानां त्वामिह बह्वये श्रियं स्वाहा मनसः काममाकुतिं वाचः सद्यमशीमहि पशूनागुं रोमन्नस्तिमहि श्रीश्रीरामिषः स्वाहा कर्धमेन प्रजा भूतामयि सम्भव कर्धमा श्रियं वासयमे कुले मातरं पद्ममालिनीं स्वाहा आपसृजन्तु स्निग्धानि चित्रीतवसुमे गृहे निजा देवी मातरं श्रियं वासयमे कुले स्वाहा आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेमवर्णीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममाह स्वाहा आर्द्रां निःकरणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममाह स्वाहा तां आवह जातवेदो लक्ष्मीं मुनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्य स्वाहां विन्देयं पुरुषाहं स्वाहा श्रियो जातश्रियानिर्याय श्रियं वयो जरितृभ्यो ददातु श्रियं वसानां मृतत्वमान् भवन्तुसज्जासुनिधां यद्रौ स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा स्वाहा घृतेन स्वाहा यज्ञ भगवान् ओम मళ్ళీ నెయ్యి వేస్తుంది ओम पूर्णाहुतिमतं ज्योति सर्वं वै पूर्णाहुति सर्वमेवाप्नोति अधो यं वै पूर्णाहुति अस्यामेव प्रतिष्ठति वसोद्धारां ज्योति वसोर्मेधारा सदिति वा एषा ह्रूयते घृतस्य वा एनामेषा धारामुस्मिन् लोके पिन्वमानोपतिष्ठता आज्येन जुहोति तेजो वा आज्यं तेजो वसोद्धारा ते सेवास्मै तेजो वरुन्धेधो कामा वै वसोद्धारा कामानेवा वरुन्धे पूर्णाहुति मुहूर्तो अस्तु ఆ గడ్డ మీద కొంచెం పసుపు కుంకుమ అక్షంతలు వేయండి యజ్ఞయుతాభ్యమః ధ్యాయామి ధ్యానమోపేమవహేమవహమపరిణవరత్నసేన సింహాసనం సమర్పయామి అదితే నమగ్గుస్తా स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलं आयुष्यं तेजः आरोग्यं देहि मे हव्यवाहन